तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं पुत्र पौत्रादि सर्वं गृहं बांधवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं यशो मेगतं दिक्षु दान प्रताप जगत्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत् वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्य वा के मनो यस्य लग्नम् सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं कलत्रं धनं पुत्र पौत्रा
ददि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् यशो मेघतम दिक्षुदान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुद्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरो किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादि वेदो मुखे
स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मेघतम दिक्षु दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् क्षमा मण्डले भूप भूपाल बृन्द
यशो मेघकं दिक्षुदान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे तनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरो किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मेघकं दिक्षुदान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् Thank you.
तस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम् तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्य वाके मनो यस्य लग्नम् सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्
यशश्चारु चित्रं धनं मेरु तुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम्। पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। यशो मेघतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्य वाके मनो यस्य लग्नम्। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। कलत्रं धनं पुत्रपौत्रादि
ददि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मेघतम दिक्षु दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे लभे द्वांछितार्थं पदं ब्रह्मसंज्ञं गुरोरुद्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरो किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादि वेदो मुखे शास्त्रे
कर्मेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुद्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरु किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् क्षमा मण्डले भूप भूपाल बृन्दे सदा
दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरुरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे तनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरो किं ततः किं ततः किम् कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् किं ततः किम् यशो मे गतं दिक्षु दान प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् न भोगेन योगेन
तस्य गेहे न कार्ये न देहे मनो वर्तते मे तनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकम् यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभे द्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्यवाके मनो यस्य लग्नम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् शरीरं सुरूपं तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे तनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः गुरोरष्टकं यः पठेत् पुण्यदेहि
तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम्। तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम्। पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्य वा के मनो यस्य लग्नम्। तथा वा कलत्रं यशश्चारु चित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रि पद्मे ततः किं ततः किं ततः किं ततः किम्।
तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्य मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं ततः किं ततः किं यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मेतनर्घ्ये मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्त्यवाके मनो यस्य लग्नम् सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं